नमस्कार मित्राणि, शुभसन्ध्या। संस्कृतव्याकरणम् एकः एतादृशविषयः भवति यं विषयं पठितुं न कस्यचित् इच्छा भवति, किन्तु समाजे तादृश केचन जनाः सन्ति ये यदा व्याकरणं पाठयन्ति तदा वयं बहु आनन्देन पठामः। तस्य कारणं किमस्ति? समग्रसंसारे इत्युक्ते भिन्नभिन्नपद्धतयः सन्ति, किन्तु तासु पद्धतिषु काश्चन एतादृशाः पद्धतयः सन्ति यया अस्माकं व्याकरणपाठनं यदा भवति तेन अस्माकं बहु लाभः भवति। यथा एका पद्धतिः भवति आरोहपद्धतिः इति। इदानीन्तनसमाजे सम्पूर्णरूपेण आरोहपद्धतिद्वारा शिक्षादानं चलति। यद्यपि आरोहपद्धतिद्वारा शिक्षादानं भवति तथापि तस्य एकविकल्परूपेण अवरोहपद्धतिः इति अपि एकं भवति एव। अद्य वयम् आरोहपद्धतिविषये चर्चां कुर्मः, अन्यस्मिन् समये अवरोहपद्धतिविषये चर्चां कुर्मः एव। बहुदिनात् परं पुनश्च मेलनं भवति। आरोह इति शब्दं श्रुत्वा भवन्तः अवगन्तुम् अर्हति। आरोह अर्थात् उपरि गमनम् इति, इत्युक्ते सोपान आरोहणं करणीयं, तद्वत् एव अत्र नियमः भवति। अग्रे पठामः एव किमस्ति आरोहपद्धतिः इति। जानीमः आरोहपद्धत्याः केचन गुणाः सन्ति, केचन दोषाः सन्ति, तानपि अत्र चर्चां कुर्मः। एतावत् यदि भवन्तः नूतनाः सन्ति भवन्तः शीघ्रातिशीघ्रं इन्स्टाग्राम् मध्ये फलो कुर्वन्तु। इतः भवन्तः संस्कृतशिक्षकनियुक्तिसम्पर्क्य या कापि सूचना भवति तां सूचनां भवन्तः प्राप्तुम् अर्हन्ति इति प्रथमविषयः। द्वितीयविषयः अस्ति भवन्तः टेलिग्राम् मध्ये प्रविशन्तु। इतः भवन्तः PDF इत्यादिकं प्राप्स्यन्ति एव। अचिरात् आरम्भं कुर्मः। व्याकरणपाठनार्थं यदि वयं पश्यामः चेत् पद्धतिद्वयं भवति। एकमस्ति आरोहपद्धतिः, अन्यम् एकमस्ति अवरोहपद्धतिः। OSSTT सिलेबस् मध्ये व्याकरण अनुवादपद्धतिः, प्रत्यक्षपद्धतिः, परोक्षपद्धतिः, अन्वयपद्धतिः एताः पद्धतयः तु सन्ति एव। तेषु वयम् एतावत् पर्यन्तम् अन्वयपद्धतिः केवलम् आरोह अवरोहपद्धतिद्वयं परित्यज्य अन्यपद्धतीनां सम्पर्के चर्चां कृतवन्तः एव। तर्हि अद्य आरोहविषये चर्चां कुर्मः, अन्यस्मिन् समये अवरोहपद्धतिविषये आलोचनां कुर्मः एव। पश्यन्तु, प्राचीनकाले कथं व्याकरणशिक्षणम् आसीत्। प्राचीनकाले अस्माकं गुरुकुलम् आसीत्, एतत् संशयः एव नास्ति। प्राचीनकाले गुरुकुलेषु अस्माकम् अष्टाध्यायी पुनश्च सिद्धान्तकौमुदी वाक्यपद्यं ग्रन्थानां पठनं भवति स्म। इदानीं यत् पुस्तकम् अस्ति संस्कृतपुस्तकं विद्यालयस्तरे, किन्तु पुरातनकाले यत् संस्कृतपुस्तकम् आसीत् एतयोः मध्ये यदा भवन्तः किम् अवलोकनं कुर्वन्ति तस्मिन् समये भवन्तः ज्ञातुम् अर्हन्ति पूर्वस्मिन् समये किम् आसीत् नाम व्याकरण यदि कश्चन पठितुम् इच्छति तस्य कृते अष्टाध्यायीग्रन्थः आसीत्, सिद्धान्तकौमुदी आसीत्, वाक्यपद्यम् एतादृशविषयाः आसन् एव। किन्तु इदानीं सन्धिप्रकरणम् इति सन्धिविषये सामान्यरूपेण चर्चा भवति। कारकप्रकरणम् इति विषये केवलं चर्चा भवति। एतेषां सम्पूर्णग्रन्थानां विद्यालयस्तरे अथवा महाविद्यालयस्तरे न चर्चा भवति एव। परवर्ती समय किम् आसीत् न पारायणविधिः पुनश्च व्याख्याविधिः एवं प्रकारेण शिक्षादानं भवति स्म। ग्रन्थाः तु एते आसन्, पुस्तकानि तु एतानि आसन्। यथा अष्टाध्यायीपुस्तकम् आसीत्, सिद्धान्तकौमुदी इति पुस्तकम् आसीत्, वाक्यपद्यम् इति आसीत्। किन्तु तान् विषयान् पाठयितुम् इत्युक्ते तान् पुस्तकान् तान् ग्रन्थान् पाठयितुं पद्धतिः भिन्नम् आसीत्। यथा पारायणविधिः इत्युक्ते तस्मिन् स्थाने किम् अस्ति, छात्रः प्रातःकाले नाम उत्थाय सम्पूर्णम् इत्युक्ते किम् अस्ति तत्र अष्टाध्यायी इत्यस्य एकम् अध्यायं पारायणं करोति। वारं वारं पारायणं कृत्वा तस्य मुखस्य एव सम्पूर्णम् अष्टाध्यायी मुखस्थं भवति स्म। अतः पारायणविधिः आसीत्। परवर्ती समये किम् अस्ति व्याख्याविधिः। व्याख्यामध्ये किम् अस्ति केवलं तत्र शिक्षकः स्थित्वा व्याख्यानं करिष्यति। एतादृशी विधिः पूर्वमेव आसीत्। इदानीम् एताः विधयः न प्रचलन्ति, गुरुकुलेषु प्रचलति, किन्तु अस्माकं मौलिकशिक्षामध्ये इत्युक्ते विद्यालयशिक्षामध्ये एताः विधयः न प्रचलन्ति। तदर्थं यतोहि प्राचीनकाले एतादृशी विधिः आसीत्, अतः तस्मिन् समये किम् आसीत् शिक्षककेन्द्रितशिक्षा आसीत् एव। तत्र स्मरणशक्तेः उपरि अधिकं बलम् आसीत् एव। कदाचित् प्रश्नः भवति एव पारायणविधिः अथवा व्याख्यानविधिमध्ये किं व्याख्यानविधिः मुख्यं लक्ष्यं किम् आसीत्? तत्र मुख्यं लक्ष्यम् आसीत् छात्रस्य स्मृतिशक्तिः प्रखरा भवतु इति। यदि छात्रस्य स्मृतिशक्तिः प्रखरा भवति सः चिरकालपर्यन्तं तं विषयं स्मरणे स्थापयितुम् अर्हति एव। इत्युक्ते प्रयोगात् पूर्वं मुखस्थीकरणं मुख्यं लक्ष्यम् आसीत्। प्राचीनकाले किम् आसीत् प्रयोगः करोति, प्रयोगात् पूर्वं तस्य मुखस्थं भवतु, सूत्रं मुखस्थं भवति चेत् सः यत्र कुत्रापि तस्य प्रयोगं कर्तुम् अर्हति एव, तत्र संशयः न भवति इति। आधुनिककाले कीदृशी स्थितिः अस्ति, कीदृशी स्थितिः अस्ति पश्यन्तु।
आधुनिककाले सम्प्रति विद्यालयेषु भवन्तः पश्यन्ति सन्धि इति विषयः भवति, समास इति विषयः भवति, कारकम् इति विषयः भवति, शब्दरूपः इति विषयः भवति, धातुरूपः इति विषयः भवति। अतः एते विषयाः एव इदानीन्तन आधुनिकविद्यालयेषु पाठयन्तः सन्ति एव। एते विषयाः एव विद्यालयेषु वयं पठामः एव, अत्र संशयः अपि नास्ति कस्यचित्। विद्यालयस्य संस्कृतपुस्तकम् आनीय पश्यन्तु, तत्र सन्धि इति एकः विषयः भवति, तत्र नवमश्रेणीविषयः वदामि अहम्। इदानीमपि वयं पश्यामः चेत् महाविद्यालयेषु सिद्धान्तकौमुदी अष्टाध्यायी वाक्यपद्यग्रन्थानां पाठनं भवति, किन्तु तत्र एवं भवति अष्टाध्यायी प्रथम अध्याय, वाक्यपद्यस्य प्रथम अन्विकम् अथवा सिद्धान्तकौमुद्याः प्रथम अध्याय द्वयम् एवं प्रकारेण अथवा संज्ञाप्रकरणम् एवं प्रकारेण लघु लघु अंशान् एव पाठनं भवति, न तु सम्पूर्णम् इति पुस्तकं। सम्पूर्णपुस्तकस्य रटनम् इति करोतु एतावदपि नियमः न भवति एव। तत्र किं भवति, आरोह अथवा अवरोह पद्धतिद्वारा एव अधिकाधिकं किं भवति, शिक्षादानं भवति। आरोह अवरोह पद्धति कुत्र शिक्षादानं भवति इत्युक्ते विद्यालयस्तरे। विद्यालयस्तरे एव आरोह अवरोह पद्धतिद्वारा एव शिक्षादानं भवति, न तु महाविद्यालयस्तरे। अतः तदर्थं किं भवति, शिक्षा छात्रकेन्द्रिता भवति। छात्राणां कल्पनाशक्तिः उपरि अधिकम् अत्र ध्यानं भवति एव। पूर्वमासीत् स्मरणशक्तिः उपरि अधिकं ध्यानं, किन्तु इदानीं किम् अस्ति नाम कल्पनाशक्तिः उपरि एव अधिकं ध्यानम् इदानीन्तन शिक्षया लक्ष्यमस्ति एव। आरोह पद्धति पश्यन्तु, आरोह पद्धत्याः इतोपि नामद्वयं भवति। एषा पद्धति आविष्कारपद्धति नाम प्रसिद्धं भवति, एषा पद्धतिः मनोवैज्ञानिकपद्धतिः भवति। इतोपि किञ्चित् स्पष्टतां करोमि, एतस्य इतोपि भवति किम् आगमनपद्धतिः इति। केवलम् उत्कले एव वयम् आरोह इति वदामः, अन्यस्थानेषु आगमनपद्धतिः इति एव प्रसिद्धं भवति एव। अत्र किं भवति, लक्ष्यम् अनुलक्षणं। लक्षणम् इत्युक्ते उदाहरणं, क्षम्यतां, लक्ष्यम् अनुलक्षणं सूत्रम् अथवा नियम इति भवति। तस्य स किं करोति, उदाहरणस्य पृष्ठतः गच्छति। इत्युक्ते अत्र प्रारम्भिकसमये किं भवति, उदाहरणम् आगच्छति, परवर्तिसमये नियमः आगच्छति। अग्रे वदामि, तस्मिन् विषये स्पष्टतां करोमि। कण्ठस्थीकरणस्य आवश्यकता एव न भवति अत्र, यतोहि प्रारम्भिकसमये उदाहरणम् आगच्छति, अतः अत्र कण्ठस्थीकरणस्य आवश्यकता एव न भवति। एतत् अपि किञ्चित् स्मरन्तु, आरोहपद्धत्यां कण्ठस्थीकरणस्य आवश्यकता न भवति। यथा पूर्वं किं भवति स्म, सम्पूर्ण अष्टाध्यायी इत्युक्ते अष्टाध्यायी प्रथम संज्ञाप्रकरणं स्मरणं करोतु, इत्युक्ते अयुण् एवं प्रकारेण सम्पूर्णं 14 माहेश्वरसूत्राणाम् अभ्यासं करोतु, एवं प्रकारेण नियमः आसीत्। किन्तु इदानीं किं भवति, कण्ठस्थीकरणस्य आवश्यकता एव नास्ति अत्र आरोहपद्धत्यां। किमर्थम् इत्युक्ते अत्र प्रारम्भिकसमये नियमः आगच्छति, परवर्तिसमये अस्ति व्याकरण अध्यापनाय सुलभा पद्धतिः अस्ति। इत्युक्ते व्याकरणं यदि भवन्तः पाठयितुम् इच्छन्ति, तदर्थम् एषा पद्धतिः किम् अस्ति, अत्यन्त उपयोगी पद्धतिः भवति एव। अरस्तु महोदय एतस्य पद्धत्याः स्रष्टा भवति। कदाचित् प्रश्नः तु O60 मध्ये न आगच्छति, यतोहि अन्यत्र भवितुम् अर्हति। आरोहपद्धत्याः स्रष्टा कः अस्ति, अरस्तु महोदय भवति एव। अस्तु, अग्रे अनन्तरं पश्यामः। जोस् फल्डेन् महोदय प्रतिपाद्य, यदि छात्राणां पुरतः बहूनि उदाहरणानि दीयन्ते, ततः परं यदि नियमाश्च निश्चीयते तर्हि सा पद्धतिः आरोह इति उच्यते। इत्युक्ते प्रारम्भिकसमये जोस् फल्डेन् महोदय वदति, प्रारम्भिकसमये किं भवति, छात्राणां पुरतः उदाहरणानि भवन्ति, प्रारम्भिकसमये उदाहरणानि स्थापनीयानि, परवर्तिसमये तस्य नियमः वक्तव्यः। अनेन किं भवति, छात्राणां बौद्धिकस्तरस्य वर्धनं भवति, छात्राणां मानसिकस्तरस्य वर्धनं भवति। अत्र छात्रः उदाहरणानि प्रारम्भिकसमये प्राप्नोति, अनन्तरं सः सूत्रं प्रति गच्छति, अनेन तस्य विकासः भवति। अतः एषा पद्धतिः का उच्यते, आरोहपद्धतिः इति उच्यते। सोपानानि सन्ति, प्रारम्भिकसमये उदाहरणम्, अनन्तरम् अस्ति निरीक्षणं, पुनश्च अस्ति नियमनिर्धारणं, परवर्तिसमये अस्ति परीक्षणम् इति। इत्युक्ते प्रारम्भिकसमये उदाहरणं दातव्यं छात्राणां कृते, उदाहरणस्य निरीक्षणं करणीयं द्वितीयसोपाने, तृतीयसोपाने सूत्रं वक्तव्यं, चतुर्थसोपाने मूल्याङ्कनम् अथवा परीक्षणं करणीयमेव। अतः एतावत् स्पष्टं प्रायतः सर्वेषां। यदि स्पष्टं चेत् किञ्चित् वदन्तु एव, स्पष्टम् इति कामेण्ट् अपि कुर्वन्तु। आरोहपद्धत्याः सोपानानि विषये यदि भवन्तः ज्ञातवन्तः तर्हि एकवारम् अत्र स्पष्टतां कुर्वन्तु। अग्रे पश्यामः। अत्र के गुणाः सन्ति, आरोहपद्धत्या के गुणाः सन्ति, एतदपि किञ्चित् ज्ञातव्यम् अस्ति। उदाहरणेन लक्ष्यनिर्धारणं भवति। इत्युक्ते उदाहरणं प्रारम्भिकसमये आगच्छति, परवर्तिसमये किं भवति, तस्य नियमस्य निर्धारणं भवति, स्पष्टतां भवति। अतः शिक्षादानम् अस्माकं किं भवति, अत्यन्त आनन्ददायकं भवति, पुनश्च आकर्षकम् अपि भवति। अत्रापि न कस्यचित् स्पष्ट नाम संशयः भवेत्, यतोहि अत्र किं भवति, प्रारम्भिकसमये नियमः आगच्छति, किमर्थम् उदाहरणम् आगच्छति, उदाहरणात् परं नियमं प्रति गच्छति। यथा अत्र उदाहरणमेकं प्रदर्शयामि, पश्यन्तु, अत्र उदाहरणमेकम् अस्ति। अहं छात्रान् किं कर्तुम् इच्छामि, पञ्चमीविभक्ति पाठयितुम् इच्छामि, अथवा अपादानकारकम् इति पाठयितुम् इच्छामि। तदर्थं किं करोमि, एतादृश नाम स्लैड् मध्ये स्थापयामि अथवा बोर्ड् मध्ये एतादृशानि वाक्यानि लिखामि। विद्यालयात् छात्रः आयाति,
आकाशात् जलं पतति, देवः मनुष्यात् श्रेष्ठः, सहमत अबरः। अनन्तरं पञ्चमविभक्तिशब्दानाम् अधः एव किं करोमि, रेखाङ्कनं करोमि एव। अनन्तरं वदामि यत्र यत्र रेखाङ्कितः अस्ति ते वर्णाः ते शब्दाः कस्यां विभक्त्यां सन्ति, न छात्राः वदन्ति पञ्चमविभक्त्यां सन्ति। अस्तु, इदानीं पञ्चमविभक्तिमध्ये किं कारकं भवति, एवं प्रकारेण उदाहरणं प्रति नाम उदाहरणानि प्रारम्भिकसमये नाम स्थापयामि, अनन्तरं वदामि पञ्चमविभक्तिस्थाने किं भवति, अपादानकारकं भवति इति। अनेन छात्राणां सम्पूर्णं ज्ञानं भवति एव। अग्रे पश्यामः, एतत्तु ज्ञातवन्तः यतोहि प्रारम्भिकसमये किं भवति, उदाहरणम् अनन्तरं नियमं प्रति गच्छति एव। अनेन किं छात्राणाम् उदाहरणम् इतोपि छात्राः अन्वेषणं कुर्वन्ति। भवन्तः NCERT पुस्तकं यदि पश्यन्ति तत्र एतादृशविषयाः सन्ति व्याकरणपाठनार्थं। पद्धतिद्वारा विषयः किं भवति, स्थायी बोधगम्यं च भवति। अनेन किं भवति नाम आरोहपद्धतिद्वारा अस्माकं यः विषयः भवति सः विषयः स्थायी भवति, पुनश्च बोधगम्य, अनेन अपि छात्राणां सम्पूर्णविषयः बोधगम्यः भवति। भवन्तः एकवारं प्रयासं कुर्वन्तु, यथा संस्कृतभारतीय व्याकरणशिक्षादानं पश्यन्तु, तत्र ते किं कुर्वन्ति, प्रारम्भिकसमये वाक्यानि वदन्ति, अनन्तरं तस्य उत्तराणि वदन्ति, अनन्तरं तस्य शून्यस्थानं पूरयितुं वदन्ति। यथा पूरत इति शब्दः अस्ति, पूरत इति शब्दस्य उपस्थापनं कथं कुर्वन्ति इति चिन्तयन्तु एकवारम्। अन्यथा यदि भवन्तः एतावत्पर्यन्तं यदि संस्कृतभारत्याः सम्भाषणशिबिरं प्रति न गतवन्तः तर्हि तत्र गत्वापि पश्यन्तु। तत्र किं भवति न, प्रारम्भिकसमये सः किं वदति इत्युक्ते मन्दिरस्य पुरतः उद्यानम् अस्ति। पूरतमिति शब्दं व्यवहारं कृत्वा एकं वाक्यं वदति। द्वितीय पुनश्च वदति विद्यालयस्य पुरतः छात्रः अस्ति। एवं प्रकारेण वाक्यत्रयं वदति, अनन्तरं छात्रान् एकमेकं वाक्यं पृच्छति, छात्राः अपि एवं प्रकारेण एकमेकं वाक्यं वदन्ति, अनन्तरं वदति सः पूरत इति शब्दस्य योगे सर्वदा षष्ठीविभक्तिः भवति। एवं प्रकारेण सः व्याकरणं पाठयति। अतः एषा पद्धतिः का पद्धतिः उच्यते इत्युक्ते आरोहपद्धतिः इति उच्यते। छात्राः सफलतया अत्र भागग्रहणं कुर्वन्ति, अतः शिक्षादानमपि अस्माकं किं भवति, फलप्रदं भवति, सार्थकमपि अस्माकं शिक्षादानं भवति। यथा भवन्तः सम्भाषणशिबिरं यदि कश्चन गतवान् तत्र सः द्रष्टुमर्हति तत्र कथं शिक्षादानं भवति। आगमनसमये अपि छात्राणां मुखेषु अपि संस्कृतं सम्पूर्णरूपेण आगच्छति। अतः एतत् सर्वं कस्य प्रभावः अस्ति इत्युक्ते सम्भाषणवर्गस्य प्रभावः भवति, तेषां शिक्षादानस्य प्रभावः भवति, पद्धतीनाम् एव प्रभावः भवति एव। दोषाः के सन्ति पश्यन्तु। सर्वेषां कृते उपयोगिकारणात् मेधावी छात्राणां किं भवति, एवं मस्तिष्कसञ्चालनं त्वरया नाम शीघ्रं न भवति। यथा यदि सर्वेषां कृते उपयोगः अस्ति तर्हि यः मेधावी छात्रः अस्ति, यः टालेण्ट् छात्रः अस्ति तस्य कृते लाभदायकः न भवति, सः किञ्चित् जामिता भवति, तस्य मस्तिष्कसञ्चालनं त्वरया न भवति, शीघ्रं न भवति। बहु उदाहरणकारणात् शिक्षादानं समयसापेक्षं भवति। यथा पश्यन्तु, हम एवं प्रकारेण 5-6 उदाहरणानि स्थापयामि। इदानीं पश्यन्तु, प्रारम्भिकसमये किम् अस्ति, अहं किं सन्धि इति विषयमस्ति, चिन्तयतु। प्रारम्भिकसमये अत्र एकम् उदाहरणं, यदि प्लस् अपि यद्यपि, अति प्लस् उत्तम अत्युत्तम, इति युक्तादि इत्यादि। एवं प्रकारेण अहं यण् सन्धि पाठयामि। यण् सन्धि पाठनकाले एवं प्रकारेण उदाहरणानि केवलं प्रारम्भिकसमये 5-6 उदाहरणानि स्थापयामि। तत्र कियत् कालः गच्छति, तदनन्तरं पुनः छात्राः अपि उदाहरणानि वदन्ति, तत्रापि कियत् कालः गच्छति। अतः एकस्यां कक्षायां सम्पूर्णविषयस्य पाठनं कदापि न सम्भवति। अतः सः एव विषयः अत्र वदति, बहु उदाहरणकारणात् शिक्षादानं समयसापेक्षं न भवति। बहु उदाहरणात् प्रयोगकारणात् गृहकार्याय बोधकार्याय समय अभावः भवति। अयमपि सम्यक् विषयः अस्ति। अहमपि एकस्मिन् स्थाने डेमो रूपेण नाम दर्शितवान्, आरोहपद्धति पुनश्च अवरोहपद्धतिमध्ये प्रभेदं सम्पूर्ण प्राक्टिकल् एव दर्शितवान् एव। छात्रान् पाठनकाले अहं दर्शितवान् एव कथं कस्यां पद्धत्यां कीदृशी भवति, यथा आरोहपद्धत्यां किं भवति, अवरोहपद्धत्यां किं भवति। आरोहपद्धत्यां यदा अहं पाठितवान् तस्मिन् समये नाम बहवः छात्राः किम् बहु सम्यक् रूपेण अवगतवन्तः, किन्तु 40 अस्माकं कक्षासमयः भवति किल, 40 निमेषाभ्यन्तरे कक्षा समाप्ता न अभवत् एव। अतः अहं न तु बोधकार्यं कारितवान्, गृहकार्यमपि न अभवत्। अतः एतादृशसमस्या आगच्छति एव। अस्तु, उदाहरणमेकम् अत्र पश्यन्तु, आरोहपद्धत्या किम् अस्ति इति। प्रारम्भिकसमये प्रथमसोपानम् उदाहरणानि, यदि प्लस् अपि यद्यपि, अति प्लस् उत्तम अत्युत्तम, अत्युत्तम इति भवति, अत्र उकारस्थाने ओकारः भवत्येव, इति प्लस् आदि इत्यादि। एवं प्रकारेण उदाहरणानि प्रारम्भिकसमये कृष्णफलके लेखनीयमेव। द्वितीयसोपानं किमस्ति, उदाहरणेषु वयं दृष्टवन्तः यत् किं भवति, तत्र नियमनिर्धारणम् इति अस्ति। द्वितीयं सोपानम् इत्युक्ते उदाहरणस्य स्पष्टीकरणम्।
किं दृष्टवन्तः इ वर्णस्य परम् अन्यस्वरवर्णः भवति चेत् ई स्थाने किम् आगच्छति य इति आगच्छति। एतस्य स्पष्टतां वयं कुर्मः यथा यदि प्लस् अपि यद्यपि एवं प्रकारेण वयं तत्र किञ्चित् स्पष्टतां कुर्मः इ प्लस् अ य इति भवति इति। अनन्तरं किं वदामः इकु यणाचि अत्र किं वदामः इकु यणाचि इति सूत्रं सूत्रस्य व्याख्यां भवति इक् स्थाने यण् आदेशः भवति अर्थात् इक् वर्ण इत्युक्ते ईकार अस्ति अथवा हर्षे अथवा दीर्घीकार अस्ति तदनन्तरं यदि अन्यवर्ण इत्युक्ते अन्यस्वरवर्ण आगच्छन्ति तस्मिन् स्थाने किं भवति यकारस्य आगमः भवति ई स्थाने अकारस्य आगमः भवति। एवं प्रकारेण सूत्रस्य वदामः अनन्तरं मूल्याङ्कनं चतुर्थसोपानं तु अस्माकमस्ति मूल्याङ्कनम् एवं प्रकारेण एषा पद्धतिः चलति एव। पद्धतिसम्पर्के सर्वेषां संशयः दूरीकृतः अभवत् चेत् अग्रे गच्छामः। यदि संशयस्य दूरीकरणं जातं भवन्तः एकवारं तत्र कामेण्ट् मध्ये वदन्तु एव। कामेण्ट् मध्ये किमपि न वदन्ति अतः उत्साहः अपि न आगच्छति अत्र कक्षा इत्यादिकं स्वीकर्तुं। पश्यामः अग्रे किं वदति प्रश्नाः सन्ति केचन यथाशक्यं भवन्तः अत्र उत्तराणि तु निश्चयेन वदन्तु एव। उदाहरणमाध्यमेन संज्ञानिरूपणं भवति। उदाहरणद्वारा संज्ञा इत्युक्ते किं नियमस्य ज्ञानं कुत्र भवति अवरोह आरोह ह्यूस्टिक् परियोजना। अत्र पश्यामः चेत् सम्यक् विकल्पः किम् अस्ति न उदाहरणमाध्यमेन संज्ञानिरूपणम् इत्युक्ते आरोहप्रणाल्यां भवति एव। परवर्ती अस्ति आरोहपद्धतेः गुणरूपेण स्वीक्रियते। शिक्षादानं सुविधाजनकं भवति शिक्षादानम् आनन्ददायकं भवति पाठ्यसमापनं न समयसापेक्षं मेधाविनः छात्राः विशेषतः आहरणं कुर्वन्ति। अत्र विकल्पम् अहं पश्यामि चेत् विकल्पद्वयमिति भवितुमर्हति। किमस्ति मेधा शिक्षादानं सुविधाजनकं न भवति शिक्षादानम् आनन्ददायकमेव भवति। सम्यक् क्षम्यताम् अत्र द्वितीयविकल्पः एव सम्यक् अस्ति। शिक्षादानम् अत्र सुविधाजनकं न भवति बहूनाम् उदाहरणानां सङ्ग्रहणं बहु कष्टम् अस्ति यतोहि अत्र सर्वविधछात्राः सन्ति मेधावी छात्रः अस्ति दुर्बलछात्रः अस्ति मध्यवी छात्रः अस्ति। अतः कदाचित् भवान् 5-6 उदाहरणानि वदति तथापि दुर्बलछात्रः अपि अवगन्तुं न अर्हति। अतः अत्र शिक्षादानं सरलं न भवति बहु कष्टमस्ति। पाठ्यसमापनं न समयसापेक्षम् एतदपि सम्यक् अस्ति अतः एतदपि दोषः इति भवति। मेधाविनः छात्राः विशेषतः आहरणं कुर्वन्ति इत्युक्ते न सर्वे छात्राः आहरणं कुर्वन्ति अतः सम्यक् विकल्पः द्वितीयविकल्पः एव अस्ति। शिक्षाग्रहणम् आनन्ददायकं केवलं भवति। प्रश्नः आसीत् एव आविष्कारपद्धतिनाम्ना परिचिता प्रत्यक्ष आरोह अवरोह परोक्ष। पश्यामः चेत् अत्र सम्यक् विकल्पः किम् अस्ति आविष्कारपद्धतिः इति अस्य अन्यनाम किम् अस्ति आरोहपद्धतिः इति। प्रत्यक्षपद्धतिः तु गद्यशिक्षादाने अवरोहपद्धतिः अपि व्याकरणशिक्षादाने परोक्षपद्धतिः पद्यशिक्षादाने प्रचलति एव। परवर्ती प्रश्नं प्रति गच्छामः आविष्कारपद्धतिः का आरोह प्रत्यक्ष अवरोह परोक्ष अरे समानः प्रश्नः अस्ति। आरोहपद्धतिः एव आविष्कारपद्धतिः अन्यनाम अस्ति। आरोहपद्धतेः नामान्तरम् उच्चारणपद्धतिः पठनपद्धतिः श्रवणपद्धतिः आविष्कारपद्धतिः समानप्रश्नाः सन्ति एव। आविष्कारपद्धतिः इति भवति आरोहपद्धतेः अन्यनाम। एते प्रश्नाः पूर्वमपि आसन् परीक्षासु। मित्राणि एतदेव अद्यतनसत्रमासीत् आरोहपद्धतिविषये चर्चां कृतवन्तः। यथा प्रयासं करोमि यावत् सम्भवति OSSTT पर्यन्तं सम्पूर्ण सिलेबस् कम्प्लीट् कर्तुं यथा सम्भवं कुर्मः। अग्रे बहुविधाः परीक्षाः सन्ति तदर्थमपि प्रयासं कुर्मः। मिलामः मित्राणि तावत्पर्यन्तं विरमामि। जयतु भारतं वदतु संस्कृतं वन्दे मातरं। धन्यवादः शुभरात्रिः।